अथैकोनाशीतितमः सर्गः। निर्गतम् मकराक्षन्ते दृष्ट्वा वानरपुङ्गवाः आप्लुत्य सहसा सर्वे योद्धुकामाव्यवस्थिताः। ततः प्रवृत्तम् सुमहत्तद्युद्धम् लोमहर्षणम् निशाचरैः प्लवङ्गानाम् देवानाम् दानवैरिव वृक्षशूलनिपातैश्च गदापरिघपातनैः अन्योन्यम् मर्दयन्ति स्म तदा कपिनिशाचराः। शक्तिखड्गगदाकुन्तैस्तोमरैश्च निशाचराः पट्टिशैर्भिन्दिपालैश्च बाणपातैः समम् ततः पाशमुद्गरदण्डैश्च निर्घातैश्चापरैस्तथा कदनम् कपिसिंहानाम् चक्रुस्ते रजनीचराः बाणौघैरर्दिताश्चापि खरपुत्रेण वानराः सम्भ्रान्तमनसः सर्वे दुद्रुगुर्भयपीडिताः तान् दृष्ट्वा राक्षसाः सर्वे द्रवमाणान्मनौकसः नेदुस्ते सिंहवद्रप्ता राक्षसाजितकाशिनः विद्रवत्सु तदा तेषु वानरेषु समम् ततः रामस्तान् वारयामास शरवर्षेण राक्षसान् वारितान् राक्षसान् दृष्ट्वा मकराक्षो निशाचरः कोपानलसमाविष्टो वचनम् चेदमब्रवीत् तिष्ठ राम मया सार्धम् द्वन्द्वयुद्धम् भविष्यति त्याजयिष्यामि ते प्राणान् धनुर्मुक्तैः शितैः शरैः यत्तदा दण्डकारण्ये पितरम् हतवान् मम तदग्रतः स्वकर्मस्थम् स्मृत्वा रोषोऽभिवर्धते दह्यन्ते भृशमङ्गानि दुरात्मन्मम राघव यन्मयासि न दृष्टस्त्वम् तस्मिन् काले महावने दिष्ट्यासि दर्शनम् राम मम त्वम् प्राप्तवानिह काङ्क्षितोऽसि क्षुधार्तस्य सिंहस्येवेतरो मृगः अद्य मद्बाणवेगेन प्रेतराड्विषयम् गतः ये त्वया निहताः शूराः सहतैश्च वसिष्यसि बहुनात्र किमुक्तेन शृणु रामवचो मम पश्यन्तु सकला लोकास्त्वाम् माम् चैव रणाजिरे अस्त्रैर्वा गदया वापि बाहुभ्याम् वारणाजिरे अभ्यस्तम् येन वा राम वर्तताम् तेन वा मृधम् मकराक्षवचः श्रुत्वा रामो दशरथात्मजः अब्रवीत् प्रहसन् वाक्यमुत्तरोत्तरवादिनम् कथसे किम् वृथा रक्षो बहून्यसदृशानि ते नरणे शक्यते जेतुम् विना युद्धेन वाग्बलात् 14,000 रक्षसाम् त्वत्पिता च यः त्रिशिरादूषणश्चापि दण्डके निहतो मया स्वाशिताश्चापि मांसेन गृध्रगोमायुवायसाः भविष्यन्त्यद्य वै पापतीक्ष्णतुण्डनखाङ्कुशाः राघवेणैव मुक्तस्तु मकराक्षो महाबलः बाणौघानमुचत्तस्मै राघवाय रणाजिरे ताञ्छराञ्छरवर्षेण रामश्चिच्छेदनैकधा निपेतुर्भुवि विच्छिन्ना रुक्मपुङ्खाः सहस्रशः तद्युद्धमभवत्तत्र समेत्यान्योन्यमोजसा खरराक्षसपुत्रस्य सूनोर्दशरथस्य च जीमूतयोरिवाकाशे शब्दोज्यातलयोरिव धनुर्मुक्तस्वनोऽन्योन्यम् श्रूयते चरणाजिरे देवदानवगन्धर्वाः किन्नराश्च महोरगाः अन्तरिक्षगताः सर्वे द्रष्टुकामास्तदद्भुतम् विद्धमन्योन्यगात्रेषु द्विगुणम् वर्धते बलम् कृतप्रतिकृतान्योन्यम् कुरुताम् तौ रणाजिरे राममुक्तांस्तु बाणौघान् राक्षसस्त्वच्छिनद्रणे रक्षो मुक्तांस्तु रामो वैनैकधा प्राच्छिनच्छरैः बाणौघवितताः सर्वा दिशश्च प्रदिशस्तथा सञ्छन्ना वसुधा चैव समन्तान्न प्रकाशते ततः क्रुद्धो महाबाहुर्धनश्चिच्छेदसंयुगे अष्टाभिरथनाराचैः सूतम् विव्याधराघवः भित्त्वा रथम् शरैरामो हत्वा अश्वानपातयत् विरथो वसुधास्थः स मकराक्षो निशाचरः
तत्तिष्ठद्वसुधाम् रक्षः शूलम् जग्राहपाणिना त्रासनम् सर्वभूतानाम् युगान्ताग्निसमप्रभम् दुरवापम् महच्छूलम् रुद्रदत्तम् भयङ्करम् जाज्वल्यमानमाकाशे संहारास्त्रमिवापरम् यम् दृष्ट्वा देवताः सर्वा भयार्ता विद्रुता दिशः बिभ्राम्य च महच्छूलम् प्रज्वलन्तम् निशाचरः सक्रोधात् प्राहिणोत्तस्मै राघवाय महाहवे तमापतन्तम् ज्वलितम् खरपुत्रकराच्युतम् बाणैश्चतुर्भिराकाशे शूलम् चिच्छेद राघवः स भिन्नो नैकधा शूलो दिव्यहाटकमण्डितः यशीर्यतमहोल्केव रामबाणार्दितो भुवि तच्छूलम् निहतम् दृष्ट्वा रामेणाक्लिष्टकर्मणा साधु साध्विति भूतानि व्याहरन्ति नभो गताः तम् दृष्ट्वा निहतम् शूलम् मकराक्षो निशाचरः मुष्टिमुद्यम्य काकुत्स्थम् तिष्ठ तिष्ठेति चाब्रवीत् स तम् दृष्ट्वा पतन्तम् तु प्रहस्य रघुनन्दनः पावकास्त्रम् ततो रामः सन्दधेतु शरासने तेनास्त्रेण हतम् रक्षः काकुत्स्थेन तदारणे सञ्छिन्न हृदयम् तत्र पपात च ममार च दृष्ट्वा ते राक्षसाः सर्वे मकराक्षस्य पातनम् लङ्कामेव प्रधावन्त रामबाणभयार्दिताः दशरथ नृपसूनुबाणवेगैरजनिचरम् निहतम् खरात्मजम् तम् प्रददृशु रथदेवताः प्रहृष्टा गिरिमिव वज्रहतम् यथा विकीर्णम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 19तमः सर्गः।